सैरेन्द्रियाः तदनु सैरेन्द्रियास्तदनु चिरं स्मर आतुरायाः स्मरातुराया यादः अभूः यादोभू सललितम् उद्धवेन सललितमुद्धवेन सार्धम् आवासं त्वद् उपगम उत्सवं त्वदुपगमोत्सवं सदा एव सदैव ध्यायन्त्या प्रतिदिनवाससज्जिकायाः प्रतिदिनवाससज्जिकाया सैरेन्द्रियास्तदनुचिरं स्मरातुराया यादोभूसललितमुद्धवेन सार्धम् आवासं त्वदुपगमोत्सवं सदैव ध्यायन्त्या प्रतिदिनवाससज्जिकाया उपगते त्वयि पूर्णमनोरथां प्रमदसम्भ्रमकम्प्रपयोधरां विविधमाननम् आददतीं मुधा रहसितां रमयाञ्जकृषे सुखम् उपगते त्वयि पूर्णमनोरथां प्रमदसम्भ्रमकम्प्रपयोधरां विविधमाननमाददतीं मुधा रहसितां रमयाञ्जकृषे सुखम् पृष्ठावरं पुनः असौ अवृणोद् वरागी भूयः त्वया सुरदम् एव निशान्तरेषु पृष्ठावरं पुनरसाववृणोद्वरागी भूयस्त्वया सुरदमेव निशान्तरेषु निशान्तरेषु सायुज्यम् अस्तु इति वदेद् बुधः एव कामं सामीप्यम् अस्तु अनिशम् इति अपि न अब्रवीद् किम् सायुज्यमस्त्विति वदेद् बुध एव कामं सामीप्यमस्तु अनिशमित्यपि न ब्रवीत् किम् पृष्ठावरं पुनरसाववृणोद्वरागे भूयस्त्वया सुरदमेव निशान्तरेषु सायुज्यमस्त्विति वदेद्बुध एव कामं सामीप्यमस्त्वनिशमित्यपि न ब्रवीत् किम् ततः भवान् देव निशासु कासुचिद् मृगीदृशं तां निभृतं विनोदयन् ततो भवान् देव निशासु कासुचिन्मृगीदृशं तां निभृतं विनोदयन् अदाद् उपश्लोकः इति श्रुतं सुदं सः नारदाद् सात्वद तन्त्रविद्बभौ अदादुपश्लोक इति श्रुतं सुदं स नारदाद् सात्वद तन्त्रविद्बभौ ततो भवान् देव निशासु कासुचिन्मृगीदृशं तां निभृतं विनोदयन् अदादुपश्लोक इति श्रुतं सुदं स नारदा सात्वद तन्त्रविद्बभौ अक्रूरमन्दिरम् इतः अद बल उद्धवाभ्याम् अभ्यर्चितः बहुनुदः मुदितेन तेन अक्रूरमन्दिरमिधोद
बलोद्धवाभ्याम् अभ्यर्चितो बहुनुदो मुदितेन तेन एनं विसृज्य विपिन आगत पाण्डवेयवृत्तं विवेदित तदा धृतराष्ट्रज्येष्ठम् अक्रूरमन्दिरमितोदबलोद्धवाभ्यामभ्यर्चितो बहुनुदो मुदितेन तेन एनं विसृज्य विपिनागतपाण्डवेयवृत्तं विवेदित तदा धृतराष्ट्रज्येष्ठम् विकाताद् जामादुः परमसुहृदः भोज नृपतेः जरासन्ते रुन्दति अनवधिरुषा अन्ते अद मधुराम् विकाताजामादु परमसुहृदो भोज नृपतेर्जरासन्ते रुन्दत्यनवधिरुषान्तेद मधुराम् रदाद्यैः द्योः लब्धैः कतिपयबलः त्वं बलयुधः त्रयोविंशति अक्षौहिणी तद् उपनीतं समहृदाः रदाद्यैर्द्योर्लब्धैः कतिपयबलस्त्वं बलयुधस्त्रयोविंशति अक्षौहिणी बलयुधस्त्रयोविंशत्यक्षौहिणी तदुपनीतं समहृदा विघाताजामादो परमसुहृदो भोज नृपतेर्जरासन्ते रुन्दत्यनवधिरुषान्तेद मधुराम् रदाद्यैर्द्योर्लब्धैः कतिपयबलस्त्वं बलयुधस्त्रयोविंशत्यक्षौहिणी तदुपनीतं समहृदा बद्धं बलाद् अद बलेन बलोत्तरं त्वं भूयः बल उद्यमरसेन मुमोचित एनं बद्धं बलादद बलेन बलोत्तरं त्वं भूयो बलोद्यमरसेन मुमोचितेनं निःशेष दिग्जय समाहृद विश्वसैन्याद् कः अन्यः ततः हि बल पौरुषवान् तदानीं निःशेष दिग्जय समाहृद विश्वसैन्याद् कोऽन्यस्ततो हि बलपौरुषवांस्तदानीं बद्धं बलादद बलेन बलोत्तरं त्वं भूयो बलोद्यमरसेन मुमोजितैनं निःशेष दिग्जय समाहृद विश्वसैन्यात् कोऽन्यस्ततो हि बलपौरुषवांस्तदानीं भग्नः सः लग्नहृदयः अपि नृपैः प्रणुन्नः युद्धं त्वया व्यदित षोडशकृत्वः एवं भग्नसलग्नहृदयोऽपि नृपैः प्रणुन्नो युद्धं त्वया व्यदित षोडशकृत्व एवं अक्षौहिणीः शिव शिव अस्य जगन्त विष्णो सम्भूय सैग नवति त्रिशतं तदानीम् अक्षौहिणी शिव शिवास्य जगन्त विष्णो सम्भूय सैग नवति त्रिशतं तदानीम् भग्नसलग्नहृदयोऽपि नृपैः प्रणुन्नो युद्धं त्वया व्यदित षोडशकृत्व एवम् अक्षौहिणी शिव शिवास्य जगन्त विष्णो
सम्भूय सैगनवतित्रिशतं तदानीम्। अष्टादशेस्य समरे समुपेयुषि त्वं दृष्ट्वा पुरः अद पुरोद यवनत्रिकोट्या त्वष्ट्रा विदाप्य पुरमाशु पयोधिमध्ये तत्राद योगबलदा स्वजनान् अनैषी। अष्टादशेस्य समरे समुपेयुषे त्वं दृष्ट्वा पुरोद यवनत्रिकोट्या त्वष्ट्रा विदाप्य पुरमाशु पयोधिमध्ये तत्रादयोगबलद स्वजनाननैषि। पद्भ्यां त्वं पद्ममाली चकित इव पुराद् निर्गतः धावमानः। पद्भ्यां त्वं पद्ममाली चकित इव पुरा निर्गतो धावमानो म्लेच्छेषेण अनुयातः वद सुहृद विहीनेन शैले न्यलैषीः। म्लेच्छेषेणानुयातो वद सुहृदविहीनेन शैले न्यलैषी। सुप्तेन अङ्घ्र्या हदेन धृतम् अध मुजुकुन्तेन भस्मीकृते अस्मिन्। सुप्तेनाङ्घ्र्याहतेन धृतमद मुजुकुन्तेन भस्मीकृतेऽस्मिन्। भूपायाः अस्मै गुह अन्तः सुललित वपुषा तस्तिषे भक्तिभाजे। भूपायास्मै गुहान्त सुललित वपुषा तस्तिषे भक्तिभाजे। पद्भ्यां त्वं पद्ममाली चकित इव पुरा निर्गतो धावमानो म्लेच्छेषेणानुयातो वद सुहृदविहीनेन शैले न्यलैषी। सुप्तेनाङ्घ्र्याहतेन धृतमद मुजुकुन्देन भस्मीकृतेऽस्मिन्। भूपायास्मै गुहान्त सुललित वपुषा तस्तिषे भक्तिभाजे। ऐक्ष्वागहं विरक्तः अस्मि अखिल नृपसुखे। विरक्तोऽस्म्यम् अखिल नृपसुखे। विरक्तोऽस्म्यखिल नृपसुखे। त्वद् प्रसाद एककाङ्क्षी। त्वत्प्रसादैककाङ्क्षी। हा देवा इति हा देवेति स्तुवन्तं वरविददिषु तं निःस्पृहं वीक्ष्य हृष्यन्। ऐक्ष्वागोऽहं विरक्तोऽस्म्यखिल नृपसुखे त्वत्प्रसादैककाङ्क्षी। हा देवेति स्तुवन्तं वरविददिषु तं निःस्पृहं वीक्ष्य हृष्यन्। मुक्तेः तुल्यां च भक्तिं दुद सकलमलां मोक्षम् अपि आशु दत्त्वा कार्यं हिंसा विशुद्ध्यै
इति च तदा प्राप्त लोकप्रतीत्यै मुक्ते स्तुल्यां च भक्तिं दुद सकलमलां मोक्षमप्याशु दत्त्वा कार्यं हिंसाविशुद्ध्यै तव इति च तथा प्राप्तलोकप्रतीत्यै ऐक्ष्वागोऽहं विरक्तोऽस्म्यखिलनृपसुखे त्वत्प्रसादैककाङ्क्षे हा देवेति स्तुवन्दं वरविददुषितं निःस्पृहं वीक्ष्य हृष्यन् मुक्ते स्तुल्यां च भक्ते दुदसकलमलां मोक्षमप्याशु दत्त्वा कार्यं हिंसाविशुद्ध्यै तव इति च तदा प्राप्तलोकप्रतीत्यै तदनु मधुरां गत्वा चमूं यवनाहृदां मगधपतिना मार्गे सैन्यैः पुर इव निवारितः तदनु मधुरां गत्वा हत्वा चमूं यवनाहृदां मगधपतिना मार्गे सैन्यैः पुरेव निवारितः चरमविजयं दर्पायास्मै प्रदाय पलायितः जलधि नगरीं यादः वादालय ईश्वर पाहि माम् चरमविजयं दर्पायास्मै प्रदाय पलायितो जलधि नगरीं यादो वादालयेश्वर पाहि माम् तदनु मधुरां गत्वा हत्वा चमूं यवनाहृदां मगधपतिना मार्गे सैन्ये पुरेव निवारितः चरमविजयं दर्पायास्मै प्रदाय पलायितो जलधि नगरीं यादो वादालयेश्वरा पाहि माम्।